Welcome to EPG पाठशाला। EPG पाठशाला पक्षतः सर्वेषां सर्वासां च कृते स्वागतं सुस्वागतं व्याहरते प्रोफेसर किशोर चंद्र पाढ़ी। इदं त्रयोदशपत्रं पाठ्यग्रन्थः भवते लघुशब्देन्दुशेखरः। कारकप्रकरणं कारकप्रकरणस्य आलोच्य सूत्रं भवते ध्रुवमपाये अपादानम्। अस्य पाठस्य मुख्यांशाः एवं भवन्ति। ध्रुवलक्षणं, सूत्रे ध्रुवग्रहणस्य प्रयोजनं, नागेशमते सूत्रार्थः, अपायपद उपात्तस्य प्रयोजनं, अपादानत्वशक्तिविमर्शः, परस्मरस्मात् मेषौ अपसरतः इत्यत्र अपादान संज्ञा साधनं, धनुषा विद्यते इत्यत्र अपादान संज्ञा अभावः। आदौ उपक्रमः प्रस्तूयते। इदं संज्ञासूत्रम्। अनेन सूत्रेण अपादान संज्ञा विधीयते। भवन्तः जानन्ति षट्कारकाणि सन्ति, तेषु अपादानकारकम् अन्यतमं भवति। अष्टाध्याय्याम् अपादानकारकम् आदौ वर्तते, अर्थात् ध्रुवमपाये अपादानम् इति सूत्रम् अष्टाध्याय्याम् आदौ उपदिष्टम्। ततः अन्यानि कारकाणि उपदिष्टानि सन्ति। अतः अपादानकारकम् उतराणि कारकाणि बाधन्ते इति भाष्यकारेण प्रतिपादितम्। अपाये नाम विश्लेषे अर्थात पार्थक्ये ध्रुवस्य अवधिभूतस्य अपादान संज्ञा विधीयते। अतः अवधिः पंचम्यर्थः इति भूषणसारे कौण्डभट्टेन उक्तम्। आश्रयो अवधिरुद्देश संबंधः शक्तिरेव वा इति। विश्लेषजनक क्रियायाम् अवधिभूतं कारकम् अपादान संज्ञं भवति इति सूत्रार्थः प्रतिपादितः। अधुना सूत्रार्थः प्रस्तूयते। अत्र सूत्रे ध्रुवपदं वर्तते। ध्रुवं प्रथमान्तं पदम्, अपाये सप्तम्यन्तं पदम्, अपादानं प्रथमान्तं पदम्। त्रिपदात्मकम् इदं सूत्रम्। कारके इति अधिकारो वर्तते। कारके इति सप्तम्यन्तं पदं प्रथमान्तेन विपरिणम्यते। अपाये विश्लेषे यत् ध्रुवम् अवधिभूतं कारकं तत् अपादान संज्ञं स्यात् इति अर्थः। अत्र ध्रुवमपाये इति संज्ञे एवं अपादाने इति संज्ञा भवति। अधुना ध्रुवपदार्थः विवेच्यते। ध्रुगतिस्थैर्ययोः इति धातोः पचादि अच् प्रत्यये उटादित्वात् ङित्वेन उवङ्गादेशे ध्रुवम् इति पदं निष्पन्नम्। अथवा ध्रुवस्थैर्ये इति धातोः इगुपध ज्ञा प्री किरः कः इति सूत्रेण क प्रत्यये ध्रुवपदं सिद्धम्। ध्रुवं नाम स्थिरम् इति अर्थः प्रतिपादितः पतंजलिना। अपाय शब्दार्थः प्रस्तूयते। अपायः विश्लेषः इति सिद्धान्तकौमुद्यां भट्टोजीदीक्षितेन उक्तम्। लोके तु अपाय शब्दः नाशरूपे अर्थे प्रसिद्धः। अपायः नष्टः इति लोके ज्ञायते, किन्तु अत्र शास्त्रे विभागजनक व्यापारः अपायः इति नागेशेन प्रतिपादितम्। अत्र
पतनमात्रं न अपायः किन्तु विभागजनक व्यापारः अपायः इति स्वीकर्तव्यः। मथुराः पाटलिपुत्रकेभ्यः आढ्यतराः इत्यत्र पंचमी न स्यात् इति शंका। सर्वदा आदौ संयोगसत्ता वर्तते, ततः विभागः। मथुराः पाटलिपुत्रेभ्यः आढ्यतराः इति वाक्ये पाटलिपुत्रक माथुरयोः परस्परं पूर्वकाले संयोग नास्ति, अतः विभागोपि न संभवति। विभागस्य अभावात् पाटलिपुत्रकेभ्यः इत्यत्र अपादान संज्ञा न सिद्ध्यति। यदि अपादान संज्ञा न स्यात् तर्हि कथं पंचमी विभक्तेः विधानं कृतम् इति शंका आगच्छति। अत्र समाधानं क्रियते। वस्तुतः विभागश्च न वास्तव संबंध पूर्वक वास्तव एव गृह्यते, किंतु बुद्धि परिकल्पितोपि संबंध पूर्वको बुद्धि परिकल्पितो अपि। अर्थात माथुराः पाटलिपुत्रकेभ्यः आढ्यतराः इति वाक्ये बुद्धि परिकल्पित विभागः स्वीकरणीयः। यथा बंध्यासुतः इत्यत्र बुद्धि परिकल्पितः पुत्रः अंगीकृतः, यतोहि बंध्यायाः सुतः न वर्तते, बंध्यायाः पुत्रः नास्ति। तत्र बंध्यासुतः इति वाक्यात् कथम अस्माकम् अर्थबोधः भवति? तत्र यथा बुद्धि परिकल्पितः अर्थः अस्माभिः वैयाकरणैः अंगीकृतः, तथैव अत्रापि वैयाकरणैः बौद्धार्थः अंगीकृतः। एवं च अत्र बुद्धि परिकल्पित विभागः अस्त्येव। अतः अत्र वाक्ये बुद्धि परिकल्पित अपाय आश्रयणेन भाष्ये पंचमी साधिता। सूत्रे ध्रुवग्रहणं किमर्थम् इति शंका उदेति। अर्थात ध्रुवम अपाये अपादानम इति सूत्रस्य स्थाने अपाये अपादानम एव सूत्रं करणीयं, ध्रुवग्रहणं किमर्थम् इति प्रश्नः आगच्छति। विभागजनक व्यापार निष्पादने कारकस्य अपादान संज्ञा स्यात् इति अर्थके अपाये अपादानम् इति सूत्रं करणीयं स्यात्। अतः ध्रुवग्रहणं किमर्थम् इति शंका उत्थापिता। अत्र समाधानं क्रियते। इत्थं स्वीकारे, अर्थात अपाये अपादानम् इति सूत्रस्य स्वरूपं यदि स्यात् तदा विभागजनक व्यापारस्य अपादान संज्ञापत्तिः स्यात्। विभागजनक व्यापारस्य अपादान संज्ञा वारणाय सूत्रे ध्रुवग्रहणम् आवश्यकम् इति नागेशेन समाहितम्। सूत्रे ध्रुवग्रहणं व्यर्थम् इति पुनरपि शंका उत्थाप्यते। ध्रुवग्रहणाभावे विभागजनक व्यापारश्रयस्य अपादान संज्ञा प्राप्ता। एवं च स्वतंत्रः कर्ता इति सूत्रेण कर्तृसंज्ञा अपि प्राप्ता। तत्र यदा एकस्मिन् समये संज्ञाद्वयोः सन्निवेशः अपादान संज्ञायाः उपस्थितिः भवति, कर्तृसंज्ञायाः अपि उपस्थितिः भवति, तर्हि का संज्ञा विधेया? तत्र परत्वात् कर्तृसंज्ञायाः एव बोधः। अर्थात कर्तृसंज्ञायाः परत्वात्
कर्तृसंज्ञा अपदान संज्ञां बाधते। अतः विभागजनक व्यापाराश्रयस्य कर्तृसंज्ञा न स्यात् न तु अपादान संज्ञा। अतः ध्रुवग्रहणं व्यर्थम् इति शंका भवति। अत्र समाधानम् उपस्थाप्यते। ध्रुवग्रहणाभावे एकत्र कर्तृसंज्ञा अपादान संज्ञयोः प्राप्तिर्भवति। अपादान संज्ञा कर्तृसंज्ञायाः अपवादभूता स्यात्। यतो हि पचति इत्यादि धातु योगे कर्तृसंज्ञा चरितार्था। सर्वत्र व्यापाराश्रयस्य कर्तृसंज्ञायाम् अपादान संज्ञायाः प्रवृत्तिस्थलं किमपि नास्ति। अतः निरवकाश विधिर्भवति। अतः विभागजनक व्यापाराश्रये प्राप्तां कर्तृसंज्ञां बाधित्वा अपवादत्वात् अपादान संज्ञा स्यात्। अतः विभागजनक व्यापारस्य अपादान संज्ञा वारणाय ध्रुवमपाये अपादानम् इति सूत्रे ध्रुवग्रहणम् आवश्यकम् अस्ति। कयटादीनां मते ध्रुवलक्षणम् उपस्थाप्यते। विभागजनक व्यापाराश्रयत्वे सति विभागाश्रयत्वं ध्रुवत्वम् इति कयटादयः प्रतिपादयन्ति। भूषणसारेपि कौण्डभट्टेन प्रकृतधात्वर्थ प्रधानीभूत व्यापारवनाश्रयत्वे सति तज्जन्य विभागाश्रयत्वं ध्रुवत्वम् इति ध्रुवलक्षणम् अंगीकृतम्। अत्रार्थे भर्तृहरिमतमपि समुपस्थापितं मया। अपाये जदुदासीनं चलं वा जदि वावचलं ध्रुवमेव तदावेशात् तद अपादानम् उच्यते इति भर्तृहरिणा वाक्यपदीये उक्तम्। अपाये विभागजनक व्यापारे यद उदासीनम अर्थात विभागजनक व्यापारम नाश्रयति किंतु ध्रुवमेव आश्रयति। चलं वा भवतु अचलं वा भवतु तत्र चिंता न कार्या। व्यापार अनाश्रयत्वात् ध्रुवत्वम्। अचलस्य उदाहरणं यथा वृक्षात् पत्रं पतति। अत्र वाक्ये पतति इति क्रियापदं भवति एवं वृक्षात् इति अपादानपदं। कर्तृवाचकं पदं भवति पत्रं। किं पतति? पत्रं पतति। तत्र व्यापाराश्रयः कर्ता भवति। अतएव पतधातोः व्यापारस्य आश्रयः भवति पत्रम्। अत्र पत्रस्य कर्तृसंज्ञा भवति। व्यापारं वृक्षः नाश्रयति किन्तु विभागम् आश्रयति। अतएव एतद् लक्षणम् अत्र प्रवर्तितं भवति। विभागजनक व्यापारे यद उदासीनम अर्थात विभागजनक व्यापारम नाश्रयति किंतु ध्रुवमेव इति उच्यते। अत्र वृक्षः भवति ध्रुवम् एवं च विभागजनक व्यापारम नाश्रयति। विभागाश्रयत्वे सति व्यापाराश्रयम् यस्य नास्ति तद्भवति अपादानम्। चलस्य उदाहरणं भवति धावतः अश्वात् पतति। तत्र अश्वात् इत्यत्र अपादान संज्ञा भवति
किंतु तत्र ध्रुवत्वम् अस्ति। किमर्थम् इति चेत् यतो हि अश्वः विभागजनक व्यापारं नाश्रयति, अतएव ध्रुवत्वम् अस्ति। किंतु सः अश्वः न स्थिरः चलः वर्तते। अत्र भर्तृहरिकारिकायाम् अतदावेशात् इति पदम् उपन्यस्तम्। अतदावेशात् इत्यस्य अर्थः भवति विभागजनक व्यापार अनाश्रयत्वात् इति अर्थः। अनेन व्यापार अनाश्रयत्वे सति विभागाश्रयत्वं ध्रुवत्वम् इति सिद्धान्तितम्। अत्र विषये नागेशस्य मतं विवेच्यते। कयट प्रदत्तस्य ध्रुवलक्षणस्य प्रत्याख्यानं कृतं नागेशेन। नागेशभट्टस्य मते अत्र सूत्रे ध्रुवपदं स्थिरार्थकं भवति। भाष्यकारस्यापि एष एव विचारः। तत्र हि भाष्ये तस्तात् स्वात् पतितः धावतः स्वात् पतितः इत्यादौ ध्रुवत्वाभावात् अपादान संज्ञा न प्राप्नोति इति शंका उत्थापिता। एवंच अध्रुवस्य अविवक्षितत्वम् अत्र इति समाहितं भाष्ये। अर्थात धावतः अश्वात् पतितः इति वाक्ये अश्वपदे स्थिरत्वं नास्ति, अतः ध्रुवत्वमपि नास्ति। ध्रुवत्वाभावात् अपादान संज्ञा न प्राप्नोति। एतदर्थम् अत्र ध्रुवत्वस्य विवक्षा कृता भाष्यकारेण। अतएव उक्तम् अध्रुवस्य अविवक्षितत्वम् अर्थात ध्रुवस्य विवक्षितत्वम्। यदि ध्रुवत्वं स्यात् तर्हि विवक्षयाः कापि आवश्यकता नास्ति। यदि व्यापार अनाश्रयत्वे सति विभागाश्रयत्वं ध्रुवत्वम् इति कयटादि सम्मतं ध्रुवलक्षणं स्वीक्रियते तदा भाष्यस्य असंगतिः स्यात्। यतो हि कयटमते धावतः अश्वात् पतति इत्यादौ ध्रुवत्वम् अस्ति। अश्वः पतन रूप व्यापारं नाश्रयति, एवंच विभागम् आश्रयति। अतः सतः अध्रुवस्य अविवक्षा इति भाष्यकारेण यदुक्तं तद असंगतं स्यात्। एवंच लोके स्थिर रूपार्थे ध्रुव शब्दः प्रयुज्यते। अतः लोक प्रसिद्धं स्थिर रूपार्थं परित्यज्य व्यापारणाश्रयत्वे सति विभागाश्रयत्वम् इति अर्थकल्पने महद्गौरवं भवति। कयटमते हरिकारिकापि न संगच्छते। यतो हि कारिकायाम् अतदावेशात् इति पदं वर्तते। अस्य पदस्य कः अर्थः इति जिज्ञासायां नागेशेन कथ्यते ध्रुवत्व अविवक्षणात् इति अर्थः। अतः कयटादीनां मतं न समीचीनं प्रतिभाति। नागेशमते ध्रुवमपायपादानम् इति सूत्रस्य अर्थः प्रस्तूयते। अपाये नाम गतिविशेषे सति यद ध्रुवम् अवधिभाव उपगमाश्रयत्वे सति तदतिरिक्तस्य अवधित्व उपयोगी व्यापारस्य अनाश्रयम्
तद अपादानम इति सूत्रार्थ प्रदर्शित नागेशेन। अर्थात विभागे सति ध्रुवम अपादान संज्ञम भवति, अवधि भाव उपगमाश्रयत्वे सति अर्थात अवधित्वेन विवक्षितत्वे सति इति अर्थः। अवधित्वेन विवक्षितत्वे सति अवधित्व उपयोगी व्यापार अनाश्रयम् अपादानम् इति अर्थः। त्रस्तात् अश्वात् पतति इत्यत्र त्रस्तादेः अवधित्व उपयोगी आश्रयणेन अपादान संज्ञा न भवति इति भाष्ये शंका कृता। एवंच विद्यमानस्यापि तस्य अध्रुवस्य अविवक्षायाम् अवधि भाव उपयोगित्वम् अस्ति इति भाष्ये समाहितम्। सूत्रे अपाय पद उपातस्य प्रयोजनं विवेच्यते। विभागजनक व्यापारे ध्रुवस्य अपादान संज्ञा भवति, अतएव वृक्षस्य पर्णं पतति इत्यत्र विभागजनक पतन क्रियां प्रति ध्रुवः वृक्षः, अतः वृक्षस्य अपादान संज्ञा स्यात्। एवंच पतन क्रियायाः अवधिरपि भवति वृक्षः, अतः षष्ठी न स्यात्। प्राप्तस्य अपादानस्य वर्णाय सूत्रे अपाय पदं प्रदत्तम्। अपाय इति पदं कारके इत्यस्य क्रियाजनकत्वेन विवक्षिते तात्पर्यग्राहकम्। कारक शब्दः क्रियापरः, कारक संज्ञापरः। कारके इत्यस्य क्रियायाम् इत्यर्थ स्वीकारे क्रियायां यद ध्रुवं तत् अपादान संज्ञं भवति इत्यर्थः स्यात्। अपाये इति पदस्यापि क्रियायाम् इति अर्थः, अतः कारक पदं व्यर्थीभूय कारकत्वेन विवक्षिते इत्यर्थः संगच्छते। तथा च विभागजनक व्यापारे कारकत्वेन विवक्षिते ध्रुवस्य अपादान संज्ञा विधीयते। अतः वृक्षस्य पर्णं पतति इत्यत्र संबंधत्वेन विवक्षितस्य वृक्षस्य अपादान संज्ञा न भवति। सूत्रे ध्रुवपद उपादानस्य फलम् उपस्थाप्यते। यथा अन्येषां कारकाणां बहवो व्यापाराः सन्ति, तथा अपादान कारकस्य न स्यात् इति ध्रुवग्रहणं सूत्रे कृतम्। यथा देवदत्तः पचति इत्यत्र विक्लीति अनुकूल व्यापारवान् देवदत्तः, देवदत्तः गच्छति इत्यत्र संयोगानुकूल व्यापारवान् देवदत्तः इत्यर्थः। किंतु अपादान कारके अवधित्व स्वीकार रूप व्यापारं विना अतिरिक्तस्य व्यापारस्य बोधो न भवति। ध्रुवमात्र बोधकस्य एव अपादान संज्ञा, अर्थात अवधित्व अतिरिक्तस्य व्यापारस्य अपादान संज्ञा वारणाय सूत्रे ध्रुवग्रहणं कृतम्। एवंच सौकर्य विवक्षायां यथा असिच्छिन्नति स्थाली पचति इति प्रयोगो भवति, तथैव अश्वः पतति इति प्रयोगः कदापि न भवति इति नागेशस्याशयः। अपादानत्व शक्ति विमर्शः। अपादान शक्तिश्च प्रकृत धात्वर्थ विभागाश्रयत्व समानाधिकरण इति। अपादान समविव्याहारे विभाग एव धात्वर्थः। गम धातुः संयोगानुकूल व्यापारार्थः, अतः
काशीं गच्छति इत्यत्र अपदान संज्ञा न भवति। वृक्षात् पतति इत्यत्र वृक्ष अपादानक विभाग पूर्वक संयोगानुकूल व्यापारः पतधात्वर्थः। परस्परस्मात् मेषौ अपसरतः इत्यत्र अपादान संज्ञा न स्यात् इति शंका आगच्छति। परस्परस्मात् मेषौ अपसरतः इति वाक्ये उभयोः मेषयोः विभागजनक व्यापाराश्रयत्वात् अपादान संज्ञा न स्यात् इति शंका उदेति। अत्र समाधानं क्रियते। परस्परस्मात् मेषौ अपसरतः इत्यत्र मेषपद उपात्तयोः व्यापाराश्रयत्वात् कर्तृत्वं सिद्धम्। अत्र परस्पर शब्देन मेषस्य एव बोधः। परस्पर शब्द वाच्यः मेषः विभागजनक व्यापार अनाश्रयः। अतः परस्पर शब्द वाच्य मेषस्य अपादान संज्ञा भवति। तथा च परस्परस्मात् मेषौ अपसरतः इति प्रयोगः शुपपन्नः। परस्पर शब्द वाच्य मेषस्य अपादान संज्ञा न स्यात् इति शंका गच्छति। अत्र मेष शब्द वाच्यः मेषः परस्पर शब्द वाच्यः मेषः एकः एव। अतः मेष शब्द वाच्य मेष शब्दः व्यापाराश्रयः परस्पर शब्द वाच्यः मेषः विभागजनक व्यापार अनाश्रयः इति स्वीकृत्य कथम् अपादान संज्ञा भवति इति शंका आगच्छति। अत्र समाधानं क्रियते। वस्तुतः अत्र न कोऽपि दोषः। शब्दभेदात् अर्थभेदः। यथा आत्मा आत्मानं पश्यति इत्यत्र शब्दभेदात् भेदः स्वीक्रियते। प्रथमः आत्मन् शब्दः जीव रूप उपाध्यवच्छिन्न कर्ता निरवच्छिन्नत्ववाच्यः आत्मा कर्म। तथैव परस्परस्मात् मेषौ अपसरतः इत्यत्रापि शब्दभेदात् अर्थभेदं स्वीकृत्य परस्परस्मात् इत्यत्र अपादान संज्ञा सिद्धा भवति। एतादृश प्रयोगस्य विवक्षाधीनत्वं संसाध्यते। मेष शब्दवाच्यस्य मेषपदस्य विभागजनक व्यापाराश्रयत्वेन विवक्षा क्रियते। प्रयोगं वीक्ष्य विवक्षा भवति। विभागपूर्वकं पृष्ठतो गमनम् अपसरणं शब्दरूप उपाधि भेदेन अर्थस्य भेदः सुतरां स्वीक्रियते। अर्थात् प्रतिशब्दे शब्दालिंगितार्थ भाषते। अतः मेष शब्द परस्पर शब्दयोः भेदम् आधृत्य परस्पर शब्दवाच्यस्य मेषस्य विभागाजनक व्यापार अनाश्रयतया अपादान संज्ञा सिद्ध्यति। अत्र विषये प्राचामस्तं समुपस्थाप्यते। परस्परस्मात् मेषौ अपसरतः इत्यत्र श्रु धातोः व्यापारद्वयं विद्यते। अर्थात् यत्र एकमेषः स्थिरः अपरमेषः गतिशीलः तत्र एकः मेषः विभागजनक व्यापार अनाश्रयः अपरः विभागजनक व्यापाराश्रयः। एतादृशस्थले विभागाश्रयस्य मेषस्य अपादान संज्ञा भवति। एवं च परस्परस्मात् मेषौ अपसरतः इति प्रयोगः उपपन्नः। एवं च एकनिष्ठां गतिं प्रति
इतरस्य अपादानत्वं सिद्धं प्राचाम्मतं नागेशेन खंडितम् प्राचाम्मतं समीचीनं न प्रतिभाति यतो हि मेषद्वयनिष्ठ व्यापारयोः भेदेपि श्रुधातुना व्यापारस्य भेद परित्याग पुरस्सरम् अपत्यार्थस्य अपायार्थस्य प्रतिपादनं भवति। अतः अपादान संज्ञा कर्तृसंज्ञयोः उभयोः प्रत्यर्भवति। एवं च परत्वात् अपादान संज्ञां बाधित्वा कर्तृसंज्ञा स्यात्। किंच अनेकनिष्ठ व्यापारस्यापि धातुना एक व्यापारत्वेन बोधो भवति। तदुक्तं भाष्यकृता न वै तिङन्तानि एकशेषारम्भं प्रयोजयन्ति क्रियायाः एकत्वात् इति। अर्थात पचति च इत्यत्र एकशेष विधानं न भवति। धनुषा इत्यत्र अपादान संज्ञायाः अभावः धनुषा विद्यते इति धनुषोः व्यापारो वर्तते, अन्यथा बाणः न निस्सरति। अतः धनुषः व्यापाराश्रयत्वं विद्यते एवं च विभागाश्रयत्वम् अपि अस्ति। विभागाश्रयत्वात् धनुषः अपादान संज्ञा प्राप्नोति, व्यापाराश्रयत्वात् कर्ण संज्ञा प्राप्नोति, परत्वात् कर्ण संज्ञा भवति। अतः धनुषा विद्यते इति प्रयोगस्य उपपत्तिर्भवति। व्यधधातुना व्यापारद्वय स्वीकारे तु बाण व्यापारः बाणनिष्ठः, धनुषः व्यापारः धनुर्निष्ठः। एवं च व्यापारद्वयस्य भिन्ननिष्ठत्वात् धनुषः करणसंज्ञायाः अपादान संज्ञायाश्च प्राप्तिर्न भवति। धनुषा विद्यते इत्यत्र परत्वात् करणसंज्ञा विधाने अनुमीयते यत् विद्यते इत्यत्र व्यधधातुः एक व्यापारतया देवदत्ते धनुषी बाणे च वर्तते। बोधन क्रियायां धनुषः प्रकृष्ट उपकारकत्वात् करणसंज्ञा सिद्धा। सूत्रस्य उदाहरणं प्रस्तूयते। उदाहरणं भवति ग्रामात् आयाति। अत्र वाक्ये ग्रामः ध्रुवः अवधिभूतः विभागाश्रयश्च अतएव ग्रामस्य अपादान संज्ञा भवति। एवं च अपादाने पंचमी इति सूत्रेण पंचमी स्यात्। आयाति इत्यस्य सामान्य अर्थो भवति कर्तृवृत्ति संयोगानुकूल वर्तमान कालो व्यापारः, परंतु अपादान पंचम्यंत पद योगे कर्तृवृत्ति पूर्व देश विभाग पूर्वक उत्तर देश संयोगानुकूल वर्तमान कालो व्यापारः इति आयाति इत्यस्य अर्थो भवेत्। वृक्षं त्यजति इत्यत्र अपादान संज्ञा न भवति। वृक्षं त्यजति पक्षी इत्यत्र विभागानुकूल व्यापारः त्यज धातुः अर्थः। अतः कर्तृवृत्ति व्यापारजन्य फलाश्रयत्वात् वृक्षस्य कर्म संज्ञा प्राप्नोति। विभागाश्रयत्वात् वृक्षस्य अपादान संज्ञापि प्राप्नोति, परंतु परत्वात् कर्म संज्ञया अपादान संज्ञायाः बाधो भवति। अतः वृक्ष इत्यत्र अपादान संज्ञा न भवति। अत्र व्यापाराश्रयः पक्षी, विभागाश्रयः वृक्षः। अतः व्यापार व्यधिकरण फलाश्रयतया वृक्षस्य कर्म संज्ञायां
वृक्षं त्यजति इति प्रयोग उपपद्यते। वृक्षस्य पर्णं स्पन्दते इत्यत्र अपादान संज्ञा न भवति। वृक्षस्य पर्णं स्पन्दते इत्यत्र स्पन्द धातुः कंपनम् इत्यर्थः, न तु विभागो अर्थः। अतः अवदित्वाभावात् वृक्षस्य अपादान संज्ञा न भवति। परन्तु चल धातुः कंपनार्थेपि आसनात् चलितः इत्यत्र कथम् अपादान संज्ञा भवति इति जिज्ञासायां चल धातुः विभागार्थत्वम् अस्त्येव इति नागेशेन समाहितम्। यद्यपि चल धातुः अर्थ निर्देशे विभागार्थ न उल्लिखितः तथापि आसनात् चलितः इति भाष्य प्रयोगात् तस्य विभागार्थत्वं ध्वन्यते। इत्थं ध्रुवमपायपादानम् इति सूत्रं व्याख्यातम्। अधुना पाठ्यस्य सारांशः उपस्थाप्यते। ध्रुवमपायपादानम् इति अपादान संज्ञा विधायकं सूत्रम्। ध्रुवस्य अपादान संज्ञा विधीयते विभागजनक व्यापाराश्रयत्वे सति व्यापार अनाश्रयत्वं ध्रुवत्वम् इति प्राचां मतम्। ध्रुवं स्थिरम् इति नागेशस्य मतम्। अपायः विश्लेषः विभागजनक व्यापारः। विभागः न वास्तव संबंध पूर्वक वास्तव एव बुद्धि परिकल्पित विभागोपि स्वीकरणीयः। कर्तृसंज्ञा वारणाय सूत्रे ध्रुवग्रहणं कृतं। धावतः स्वात् पतति इत्यत्र अश्वपदे ध्रुवत्वस्य विवक्षा भवति। विभागे सति ध्रुवत्वम् अपादान संज्ञं भवति इति सूत्रे अपादान पद उपादानात् वृक्षस्य पर्णं पतति इति प्रयोगः सिद्ध्यति। शब्दभेदात् अर्थभेदः इति स्वीकृत्य परस्मरस्मात् मेषौ अपसरत इत्यत्र अपादान संज्ञा सिद्ध्यति। एवं च श्रीधातुः गतिद्वयम् अंगीकृत्य कयटेन यत् समाधानं प्रदत्तं तत्तु नागेशेन प्रत्याख्यातं। धनुषा विद्यते इत्यत्र परत्वात् कर्णसंज्ञा भवति इति शब्दः।